गायत्री रामायणं ज्याय निरतं तपस्वी वाग्मिदां वरं नारदं परिपप्रच्छा वाल्मीकिर्मुनिपुङ्गवं स हत्वा राक्षसान् सर्वान् यज्ञानघुनन्दनः ऋषिभिः पूजितः सम्यग् यधेन्द्रो विजयी पुरा विश्वामित्र स धर्मात्मा श्रुत्वा जनकभाषितम् वत्स रामधनुः पश्या इति राघवमब्रवीत् तुष्टा वास्य तदा वंशं प्रविश्य शयनीयं नरेन्द्रस्य तदा व्यतिष्ठिता वनवासं हि संख्याया वासं स्याभरणानि च भर्तारमनुगच्छन्त्यै सीतायै स्वसुरो ददौ राजा धर्मं च राजा कुलवतां कुलम् राजा माता पिता चैव राजा हितकरोनृणां निरीक्षसमुहूर्तं तु ददर्श भरतो गुरुम् उटजे राममासीनं जटावल्कलधारिणं यदि बुद्धिः कृता द्रष्टुमगस्त्यं तं महामुनिम् ध्यैव गमने बुद्धिं रोचयस्व महायसाः भरतस्यार्यपुत्रस्य श्वश्रूणां मम च प्रभो मृगरूपमिदं व्यक्तं विस्मयं जनयिष्यति गच्छ ग्रमितो रामा सुग्रीवं तं महाबलं वयस्यं तं कुरुक्षिप्रामितो गत्वाद्य राघवा देशकालो प्रतीक्षस्वा क्षममानः प्रियप्रिये सुखदुःखसहः काले सुग्रीवस गोभवा वन्द्यास्ते तु तपः सिद्धास्तापसा वितकल्मषाः प्रष्टव्याश्चापि सीतायाः प्रवृत्तिं विनयान्वितैः सनिर्जित्य पुरीं श्रेष्ठां लङ्कां तां कामरूपिणीं विक्रमे नमः तेजा हनुमातामज धनिया सगंधर्वा सिद्धाश्च परशय मम पश्यधम रामं राजीवलोचनमिमुखी तदासी महाकपे उपतस्ते विशालाक्षी प्रयता हवाहन मृदुहेतुसंहितं व्यतीतकालायतिसम्प्रतिक्षमं निशम्य तद्वाक्यमुपस्थितज्वरः धर्मात्मा रक्षणः लङ्कैश्वर्यं ध्रुवन् श्रीमान् नयं यो वज्रपाता श न चक्षुभेनापि च चालराजा सरामबानापि हतो पृषर्ताहा च छालचापं च मुमोच वीरः यस्य विक्रममासाद्य गताः तं मन्ये राघवं वीरं नारायणमनामयम् न ते ददृशिरे रामं दहन्तमरिवाहिनीं मोहिताः परमाश्रेणा गान्धर्वेण महात्मना प्रणम्य देवताभ्यश्च ब्रह्मणेभ्यश्च मैथिली बद्धाञ्जलिपुटाचेदमुवाचाग्निसमीपतः चलानात्पर्यतेन्द्रस्यागना देवाश्च कम्पिताः चचालपार्वती चापि तदाश्लिष्टा महेश्वरं दाराः पुत्राः पुरं राष्ट्रं भोगाच्छादनभाजनं सर्वमेवाविभक्तं नो भविष्यति हरीश्वरा यामेव रात्रिं शत्रुघ्नः पर्णशालां समाविशत् तामेव रात्रिं सीतापि प्रसूताधारकद्वयम् इदं रामायणं कृष्णं गायत्री बीजसंयुतं त्रिसंयम्यः पठे नित्यं सर्वपापैः प्रमुच्यते इति श्रीगायत्रीरामायणं सम्पूर्णम्